श्रीमद् वाल्मीकि रामायणम् अरण्यकाण्डं सप्तचत्वारिंशः सर्गः। काषायाम्बरावृतेः शापाद्भीता सीता स्वेतिवृत्तं निवेदयन्ती तं प्रति तदभिननादि पप्रच्छ। लब्धावकाशो रावणः स्वरावणत्वं प्रकट्य स्ववैभवनिवेदनेन विलोभयन् स्वकलत्रं भवितुं तां प्रार्थयते। रामगुणान् प्रशमन्ती सीता तदेकनिष्ठत्वं विनिवेद्य तारतम्य प्रकटयन्ती त बहुधा जगारः। रावणेन तु वैदेही तदा पृष्टा जिगीर्षुणा परिव्राजकरूपेण शशंसात्मानमात्मना। ब्राह्मणश्चातितिश्चैष अनुक्तो हीर्षपेत्तमाम् इति ध्यात्वा मुहूर्तं तु सीता वचनमब्रवीत्। दुहिता जनकस्याहं मैथिलस्य महात्मनः सीता नाम्नासि भद्रं ते रामस्य महिषी प्रिया। उषित्वा द्वादशसमा इक्ष्वाकूनां निवेशने भुञ्जानामानुषान् भोगान् सर्वकामसमृद्धिनि। तत्र त्रयोदशे वर्षे राजा मां मन्त्र्यत प्रभुः अभिषेचयितुं रामं समेतो राजमन्त्रिभिः। तस्मिन् संब्रियमाणे तु राघवस्याभिषञ्चने कैकेयी नाम भर्तारं ममार्या याच्छते वरम्। परिगृह्य तु कैकेयी श्वशुरं सुकृतेन मे मम प्रव्राजनं भर्तुर्भरतस्याभिषेचनम्। द्वावयाच्छत भर्तारं संस्यसन्धं सत्यसन्धं नृपोत्तमं नाद्य भोक्ष्येन च स्वप्स्ये न पास्येन कदाचन। एष मे जीवितस्यान्तो रामो यतभिषिच्यते इति ब्रुवाणां कैकेयीं श्वशुरो मे स पार्थिवः। आयाचतार्थैर अवन्तैर्न याञ्छां चकार सा मम भर्ता महातेजा वयसा पञ्चविंशकः। अष्टादश हि वर्षाणि मम जन्म निगण्यते रामेति प्रतितो लोके सत्यवान् शीलवान् शुचिः। विशालाक्षो महाबाहुः सर्वभूतहिते रतः कामार्थश्च महाराजः पिता दशरथ स्वयं। कैकेय्या प्रियकामार्थं तं रामं नाभ्यषेचयत्। अभिषेकाय तु पितुः समीपं राममागतं। कैकेयी मम भर्तारम् इत्युवाच ध्रुवं वचः। तव पित्रा समाज्ञप्तं ममेदं शृणु राघव। भरताय प्रदातव्यम् इदं राज्यमकण्टकम्। त्वया तु खलु वस्तव्यं नववर्षाणि पञ्च च वने प्रव्रज काकुत्स्थ पितरं मोचया नृतात्। ततेत्युवाच ततेत्युवाच तां रामः कैकेयीम् अकुतो भयः। चकार तद्वच श्रुत्वा भर्ता मम दृढव्रतः। दद्यान्न प्रतिगृह्णीयात् सत्यं ब्रूयान्न चानृतम्। एतद् ब्राह्मण रामस्य व्रतं धृतम् अनुत्तमम्। तस्य भ्राता तु वै मात्रो लक्ष्मणो नाम वीर्यवान्। रामस्य पुरुषव्याघ्रः सहाय समरेरिकारिह। सभ्राता लक्ष्मणो नाम ब्रह्मचारी दृढव्रतः। अन्वगच्छद्धनुष्पाणिः प्रवजन्तं मया सह। झटीतापसरूपेण मया सह सहानुजः।
प्रवेष्टो दण्डकारण्यं धर्मनित्यो दृढव्रतः ते वयं प्रत्युता राज्यात् कैकेय्यास्तु कृते त्रयः विचराम द्विजश्रेष्ठ वनं गंभीर मोजसा समाश्वस मुहूर्तं तु शक्यं वस्तुमिह त्वया आगमिष्यति मे भर्ता वन्यमादाय पुष्कलं रुरुन्घोदान् वराहांश त्वादायाभिशं बहु सत्वं नाम च गोरं च गोत्रं च कुलमाच्च तत्त्वतः एकश्च दण्डकारण्ये किमर्थं चरसि द्विज एवं ब्रुवत्यां सीतायां रामपत्न्यां महाबलः प्रत्युवाचोत्तरं तीव्रं रावणो राक्षसाधिपः राक्षसाधिपः येन वित्रासित लोका सदेवासुरमानुषाः अहं स रावणो नाम सीते रक्षो गणेश्वरः त्वां तु काञ्चनवर्णाभां दृष्ट्वा कौशेयवासिनीं रतिं स्वकेषु दारेषु नाधिगच्छाम्यनिन्दिते वह्निनामुत्तमस्त्रीणामाहृतानामिदस्ततः सर्वासामेव भद्रं ते ममाग्रमहिषी भव लङ्का नाम समुद्रस्य मध्ये मम महापुरी सागरेण परिक्षिप्ता निविष्टा गिरिमूर्धनि ततस्तत्र सीते मया सार्धं वनेषु विचरिष्यसि न चास्य वनवासस्य स्पृहयिष्यसि भामिनी पञ्चदास्य सहस्राणि सर्वाभरणभूषिताः सीते परिचरिष्यान्ति भार्या भवसि मे यदि रावणेनैन नैव मुक्ता तु कुपिता जनकात्मजा प्रत्युवाचन वद्याङ्गी नमनाधृत्य राक्षसं तमनाधृत्य राक्षसं महागिरिमिवाकम्प्यं महेन्द्रसदृशं पतिं महोदधिविवाक्षोभ्यं अहं राममनुव्रता सर्वलक्षणसम्पन्नं न्यग्रोधपरिमण्डलं सत्यसन्धं महाभागं अहं राममनुव्रता महाबाहुं महोत्रस्कं सिंहविक्रान्तगामिनं नृसिंहं सिंहसङ्काशं अहं राममनुव्रता पूर्णचन्द्राननं रामं राजवत्सं जितेन्द्रियं पृथकीर्तिं महाबाहुं अहं राममनुव्रता त्वं पुनर् जम्बुकः सिंहि मामेखि मामिहेच्छसि दुर्लभां नाहं शक्या त्वया स्प्रष्टुम् आदित्यस्य प्रभायता पादपान् काञ्चनान् नृत्तं महन् बहून् पश्यामि मन्दबाक् राघव बहून् पश्यसि मन्दबाक् राघवस्य प्रियां भार्यां यत्त्वमिच्छसि राक्षस यस्त्वमिच्छसि राक्षस क्षुद्धितस्य च सिंहस्य मृगशत्रोस्तरित्वनः आशीविषस्य वदनां दृष्ट्रा मादातुमिच्छसि मन्दरं पर्वतश्रेष्ठं पाणिना हर्तुमिच्छसि काककूटं विषं पीत्वा स्वस्तिमान् गन्तुमिच्छसि अक्षिसूच्या प्रमृजसि जिह्वया लेडि च क्षुरं राघवस्य प्रियां भार्याम् अधिगन्तुं त्वमिच्छसि अवसज्य शिलां कण्ठे समुद्रं तर्तुमिच्छसि सूर्याचन्द्रमसौ चोभौ पाणिभ्यां हर्तुमिच्छसि यो रामस्य प्रियां भार्यां प्रदर्शयितुमिच्छसि अग्निं प्रज्वलितं दृष्ट्वा वस्त्रेण हर्तुमिच्छसि कल्याणवृतं वृतां यो भार्यां रामस्य हर्तुमिच्छसि अयो मुखानां शूलानां मध्ये चरितुमिच्छसि रामस्य सदृशीं भार्यां योधिगन्तुं त्वमिच्छसि
यदंतरम सिंह मृग सिंह श्रृगाल श्रृगालयोर्वने यदंतरम स्यंदन निकास मुद्रयोः सुराग्र्यसैवीरकयोर्यदंतरम तदंतरम दाशरते स्तवैव च यदंतरम कांचन सीत सीत लोहयो यदंतरम चंदन वारि पंकयो यदंतरम हस्ति बिडालयोर्वने तदंतरम दाशरते स्तवैव च यदंतरम वायसवैन तेयतोर यदंतरम मद्गुम यूरयोरपि यदंतरम हंसक गृध्रयोर्वने तदंतरम दाशरते स्तवैव च तस्मिन् सहस तस्मिन् सहस्राक्ष समप्रभावे रामे स्थिते कार्मुक बाणपानौ हृतापितेहं न जरां गमिष्ये आद्यं यता मक्षिकया वर्गीर्णं मक्षिकया वगीर्णम् इतीव तद्वाक्यमदृष्टभावा सुदृष्टमुक्त्वा रजनीचरं तं गात्र प्रकम्पाद्व्यतिता बभूव वापोद्धता सा कदलीव तन्वी तां वेपमाना सुपलक्ष्य सीतां सरावणो मृत्युसमप्रभावः कलं कुलं बलं नाम च कर्म चात्मनः समाच चक्षे भयकारणार्थम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे सप्तचत्वारिंशः सर्गः।